Welcome to EPG पाठशाला। EPG पाठशाला पक्षतः सर्वेषां सर्वासां च कृते स्वागतं सुस्वागतं च व्याहरामि। इदं त्रयोदशपत्रं पाठ्यग्रन्थः लघुशब्देन्दुशेखरः। लघुशब्देन्दुशेखरस्य कारकप्रकरणम् आश्रित्य चर्चा प्रचलति। अद्य अन्यारादि तरेर्तदिक् शब्दांचुतर पदायाहि युक्ते इति सूत्रम् आधृत्य व्याख्यानं प्रचलति। आदौ पाठस्य मुख्याः एवं भवन्ति। अन्त्य इति अर्थग्रहणम्, अन्यार्थक एक शब्द योगे कथम पंचमी इति शंका, तस्याः समाधानं, चैत्रात् पूर्वः फाल्गुनः इत्यत्र पंचमी न स्यात् इति शंका, शंकायाः समाधानं च, पूर्वं कायस्य इत्यत्र पूर्व शब्द योगे कायस्य इत्यत्र कथम न पंचमी इति शंका, समाधानं च, प्रभृत्यर्थ योगेपि पंचमी भवति, कार्तिक्याः प्रभृति ज्ञापकाश्रयणं न कर्तव्यम् इति मुख्यांशाः भवन्ति। आदौ उपक्रमः। इदं विधिसूत्रम् अनेन सूत्रेण पंचमी विभक्तिर्विधीयते। उपपद विभक्ति इयम्। अन्य, आरात्, इतर, ऋते दिक्शब्दः, अंचुतर पद, आच, आहि प्रभृति पदानां योगे पंचमी विभक्ति भवति। क्रियान्वयाभावात् ध्रुवमपाये अपादानम् इति सूत्रेण अपादान संज्ञा सिद्ध्यति। अतः अपादाने पंचमी सूत्रस्य प्रवृत्तिर्न भवति। तथा च एतैः शब्दैः योगे पंचमी विधानाय पाणिनिना प्रयासः कृतः। अधुना सूत्रार्थः विवेच्यते। अन्य, आरात्, इतर, ऋते दिक्शब्द, अंचुतर पद, आच, आहि इति पदच्छेदः भवति। दिशि दृष्टः शब्दः दिक्शब्दः, अंचुः उत्तरपदं यस्य स अंचुतरपदः इति बहुव्रीहिसमासः। अन्यश्च, आरात्च, इतरश्च, ऋते च, दिक्शब्दश्च, अंचुतरपदश्च, आच्च, आहि च इति विग्रहे इतरेतर योग द्वंद्व समासे अन्यारादि तरेर्थ दिक् शब्दांचुतर पदाजाय तैः युक्तम्। अन्यारादि तरेर्थ दिक् शब्द अंचुतर पदाजाहि युक्तम्। तस्मिन् अन्यारादि तरेर्थ दिक् शब्दांचुतर पदाजाहि युक्ते इति सप्तम्यन्तम् एक पदात्मकं सूत्रमिदम्। अपादाने पंचमी इति सूत्रात् पंचमी पदम् अनुवर्तते। अन्य, आरात्, इतर, ऋते दिक्शब्द, अंचुतर पद शब्द, आच प्रत्ययान्त, आहि प्रत्ययान्तानां शब्दानां योगे पंचमी भवति इति सूत्रार्थः प्रतिपादितः दीक्षितेन। सूत्रे अन्त्य पदग्रहणम् अन्त्यार्थम् इति दीक्षितेन प्रतिपादितम्। अन्त्ये इति अर्थग्रहणम् इति तेन उक्तम्। तद्विषये विचारः क्रियते। सूत्रे अन्य पदेन न केवलं शब्दस्वरूपस्य ग्रहणं भवति किन्तु तदर्थस्य ग्रहणं भवति। तेन अन्य पर्यायवाचक शब्द योगेपि पंचमी भवति।
अन्यः, भिन्नः, इतरः इति पर्यायवाचकाः शब्दाः भवन्ति। अतः घटाद् भिन्नः इत्यादौ अनेन सूत्रेण पंचमी विहिता। अत्र अन्य शब्दः न वर्तते, किन्तु अन्य शब्दार्थकः भिन्न शब्दः, भिन्न शब्दस्य योगे अपि पंचमी भवति इति अस्य कथनस्य तात्पर्यम्। अन्य पदेन पर्यायवाचक शब्दानां ग्रहणे इतरस्यापि ग्रहणं भवेत्। अतः पुनः अत्र सूत्रे इतर ग्रहणं व्यर्थं भवति। अतएव सिद्धांत कौमुद्याम् इतर ग्रहणं प्रपंचार्थम् इति लिखितेन उक्तम्। प्रपंचार्थम् एव इतर ग्रहणम्, इतर ग्रहण अभावेपि अन्य ग्रहणेन इतर पदस्य ग्रहणं स्यात् इति लिखितस्य आशयः। अन्य शब्दस्य अर्थः भेदवान् इति नागेशः वदति। अन्य शब्दस्य भेद विशिष्टार्थकत्वं स्वीकृतं। भेदवान् पदे भागद्वयं वर्तते। भेद इति प्रकृतिभागः, वान् इति प्रत्ययभागः। अतः पटात् अन्यः घटः इत्यत्र पटात् तदनन्तरं भेद, तदनन्तरं वान् घट इति। अत्र पटस्य भेदे स्वप्रतियोगिताकत्व संबंधेन अन्वयो विधीयते। मत्तु प्रत्ययस्य वान् इति मया उक्तं, नाम तत्र मतु प्रत्ययः, मतु प्रत्ययस्य स्वरूप संबंधेन घटे अन्वयः। भेदस्य घटे अन्वयात् घटः भेदस्य अनुयोगी भवति। अतएव स्वानुयोगिकत्व संबंधेन घटस्य भेदे अन्वयो भवति। तथा च पटात् अन्यो घटः इति वाक्यस्य पट प्रतियोगिकः योः भेदः तादृश भेदानुयोगिकः पटः इति अर्थः भवति। अत्र विषये नागेशमतम् उपस्थाप्यते। अन्य शब्दस्य भेद विशिष्ट अर्थो न भवति, अपितु भेदः अर्थः। भेद शब्दे भिद् धातुः वर्तते, भेदन क्रिया अस्ति। कोऽपि अवधिः अवश्यं भवेत्। क्रियां प्रति अवधेः ध्रुवत्वम् अस्माभिः स्वीकृतम्। अतः भिन्न शब्दस्य योगे ध्रुवमपाये अपादानम् इति सूत्रेण अपादान संज्ञायां पंचमी विधानं संभवति। अतः अन्यारात् इति सूत्रे अन्य शब्दस्य अन्यार्थकत्व स्वीकारे न किमपि प्रयोजनम् इति शंका आयाति। वस्तुतः अन्यः क्रिया न भवति। अतः अन्य शब्द योगे ध्रुवमपाये अपादानम् इति सूत्रेण अपादान संज्ञा न संभवति। इत्थं अन्यारादितरेर्तदिक् इति सूत्रेण अन्य शब्दस्य योगे पंचमी विधानं करणीयम्। एवं च सूत्रे इतर ग्रहणं चरितार्थम्। अतः भाष्ये अर्थग्रहणं न कृतम्। अतः इतर ग्रहणं न प्रपंचार्थम् इति नागेशस्य मतम्। लिखितेन उक्तम् इतर ग्रहणं प्रपंचार्थम्, किन्तु नागेशेन एतद् प्रत्याख्यातम्। ध्रुवमपाये अपादानम् इति सूत्रेण अपाय शब्देन भेदस्य ग्रहणं भवति। पंचमी विभक्तेः इतरत्रापि विभागः विभक्तम् इति उक्त्वा
उक्त्वा विभागार्थकस्य विभक्ति शब्दस्य भेदार्थः अंगीकृतः। भिदिर विदारणे इति धातोः घञ प्रत्यये भेद शब्दः निष्पन्नः। भेद ज्ञानस्य विषयो भवति विदारणम्। विश्लेषजनक क्रियायाः अर्थे भेद शब्दस्य प्रयोग भवति। अतः भेद शब्द योगे ध्रुवमपाय अपादानम् इति सूत्रेण अपादान संज्ञायाः विधानं संभवति। भेद शब्दस्य क्रियार्थकत्वात् अपादान संज्ञा भवति। एवंच घटात् भेदः इत्यत्र पंचमी सिद्ध्यति। किंच अन्य शब्दस्य अन्यार्थक स्वीकारे अपि घटात् भिन्नः इत्यत्र पंचमी विभक्ति नैव संभवति। यतः अन्य शब्दस्य अर्थो भवति भेदवान्। भेदवान् इत्यस्य संबंधितया विवक्षायां घटियो भेदः इति प्रयोगः स्यात्। अन्य शब्दो न क्रियार्थकः। अतः अन्य शब्दस्य योगे अप्राप्तायाः पंचम्याः पंचमी विधानाय अन्यरात् इति सूत्रं प्रणीतं पाणिनिना। अन्यार्थक शब्दस्य ग्रहणाभावात् एव घटो न पटः इत्यत्र पंचमी नैव भवति। अन्यथा घटाद् भिन्नः पटः इत्यत्र यथा अन्यार्थक भिन्न शब्दस्य योगे पंचमी भवति तथैव नयः भिन्नार्थत्वात् घटो न पटः इत्यत्रापि अनेन सूत्रेण पंचमी भविष्यति। अन्यार्थक एक शब्द योगे कथम पंचमी इति शंका उत्थाप्यते। यदि सूत्रे अन्य शब्दस्य योगे पंचमी भवति, अन्यार्थक शब्द योगे पंचमी न भवति इति उच्येत, तर्हि घटात् एकः इत्यत्र कथम पंचमी विभक्ति स्यात् इति शंका उदेति। यतोहि एक शब्दः अन्यार्थकः। यथा उच्यते एको अन्यार्थे प्रधाने च समाने कबली तथा साधारणे समाने अल्पे संख्यायां च प्रयुज्यते। अत्र समाधानं क्रियते। वस्तुतः घटादेकः इति प्रयोगः असाधुः एव। अतः भाष्यकारेण अन्य शब्दस्य अन्यार्थकत्वं नैव स्वीकृतम्। अतएव सूत्रे इतरग्रहणं चरितार्थम् इति नागेशमतम्। आरात् शब्दस्य उदाहरणं प्रस्तूयते। आरात् बनात् इति उदाहरणम्। अत्र आरात् शब्द योगे वन शब्दात् पंचमी विभक्ति विधीयते। आरात् दूर समीपयोः इति कोशवचनात् आरात् शब्दस्य अर्थद्वयम् अस्ति। दूर समीप उभयार्थकः आरात् शब्दः। एतत् शब्द योगे पंचमी विभक्ति भवति। अत्र दुरान्तिकार्थिकेभ्यो द्वितीया इति सूत्रेण प्राप्तायाः द्वितीयायाः अनेनो बाधो भवति। ऋते शब्दस्य उदाहरणं भवति। ऋते कृष्णात् इति। अत्र वर्जन इत्यर्थः। कृष्ण साक्षात्कारं विना न सुखम् इति वाक्यस्य तात्पर्यम्। अत्र ऋते शब्दस्य योगे कृष्ण शब्दात् पंचमी विभक्ति विधीयते। दिक् शब्दस्य उदाहरणं भवति। पूर्वो ग्रामात्
अत्र दिक् शब्द इत्यस्य अर्थः भवति दिशि दृष्टः दिक् शब्दः। अत्र दिग्वाचक पूर्व शब्दस्य योगे ग्रामात् इत्यत्र पंचमी विभक्ति विधीयते। सूत्रे शब्द ग्रहण सामर्थ्यात् रूढ़्या दिशायां दृष्टस्य एव दिक् शब्दस्य ग्रहणं भवति, किन्तु यौगिकस्य इंद्रादि शब्दस्य ग्रहणं न भवति। अतएव पूर्वोग्रामात् इति उदाहरणं प्रस्तुतं दीक्षितेन। चैत्रात् पूर्वः फाल्गुनः इत्यत्र पंचमी न स्यात् इति शंका आगच्छति। चैत्रात् पूर्वः फाल्गुनः इत्यत्र पूर्व शब्दः कालवाचकः। प्रकृत सूत्रेण दिग्वाचक शब्दस्य योगे एव पंचमी विधीयते। अतः चैत्रात् इत्यत्र कालवाचक पूर्व शब्दस्य योगे पंचमी न स्यात् इति शंका उत्थापिता। अधुना समाधानं क्रियते। अत्र सूत्रे दिक्पदं नोपदिष्टं, तर्हि किम् उपदिष्टं? दिक् शब्दः इति आनुपूर्व्यः उपदेशः कृतः पाणिनिना। अर्थात् दिशि दृष्टः शब्दः इति विग्रहे दिक् शब्दः निष्पन्नः। अतएव दिगर्थे दृष्टानां शब्दानां योगे पंचमी विधीयते। चैत्रात् पूर्वः फाल्गुनः इत्यत्र यद्यपि पूर्व शब्दः कालवाचकः, तथापि दिगर्थे पूर्व शब्दस्य दृष्टपूर्वत्वात् पूर्व शब्दस्य योगे चैत्रात् इति पंचमी सिद्ध्यति। अतएव सिद्धांत कौमुद्यां संप्रति देश काल वृत्तिना योगेपि भवति इति उक्तम्। पूर्वं कायस्य इत्यत्र पूर्व शब्द योगे कायस्य इत्यत्र कथं न पंचमी इति प्रश्नः आगच्छति। पूर्वं कायस्य इत्यत्र पूर्व शब्दो वर्तते, स तु दिशि दृष्टः। अतः अन्यारादि तदिक् शब्दान्तु चरपदादाहि युक्ते इति सूत्रेण दिग्वाचक पूर्व शब्दस्य योगे काय इत्यत्र पंचमी स्यात्। तर्हि कथं संष्ट्यन्तः प्रयोगः कृतः इति शंका उदेति। नेक्स्ट अधुना समाधानम् उपस्थाप्यते। पूर्वं कायस्य इत्यत्र कायस्य पूर्वः भागः काय अवयवः। अवयववाचक पूर्व शब्द योगे अनेन सूत्रेण पंचमी न भवति। एवंच अवयववाचक पराब्दि शब्द योगेपि पंचमी न भवति। किं प्रमाणम्? तस्य परमाम्रेडितम् इति पाणिनि सूत्रम् एव प्रमाणम्। तस्य परमाम्रेडितम् इति सूत्र निर्देशात् एतत् ज्ञायते। तस्य परमाम्रेडितम् इति सूत्रेण द्विरुक्त घटकस्य उतरावयवस्य आम्रेडित संज्ञा विधीयते। अत्रापि अवयववाचक परशब्दस्य योगे अवयवीवाचकात् तत्शब्दात् पंचमी विधाने तस्मात् परमाम्रेडितम् इति सूत्रं स्यात्, परन्तु पंचमी निर्देशः नैव कृतः। एवंच षष्ट्यन्त प्रयोगो विहितः। अनेन ज्ञायते यत् अवयववाची योगे पंचमी न भवति। ज्ञापकं सर्वदा सजातीय अपेक्षं भवति। अतः अस्मात् अयं पूर्वो भागः कायस्य इति वाक्ये
अवयववाचक पूर्व शब्दस्य योगे अवयववाचकात् इदं शब्दात् पंचमी विभक्तेः बाधो न भवति। अत्र तु उत्पत्ति कालं नीत्वा अवयवे पूर्वत्वस्य परत्वस्य च व्यवहारः एव कृतः। अंचूतर पदस्य उदाहरणम् उपस्थाप्यते अधुना। प्राक् प्रत्यग्वाग्रामात् अंचूतर पदस्य अर्थो भवति यस्य उत्तरपदे अंचु धातुः वर्तते, यथा प्राक् प्रत्यक् शब्दः। अत्र प्राक् प्रत्यक् शब्दस्य च योगे ग्राम शब्दात् पंचमी साधिता। सूत्रे अंचूतर पदग्रहणं व्यर्थम् इति शंका गच्छति। प्राक् प्रत्यक् पदद्वयं दिग्वाचकम्, अतः प्राक् ग्रामात् प्रत्यक् ग्रामात् इत्यत्र दिक्शब्द योगे पंचमी विधानं संभवति। अतः पुनः सूत्रे अंचूतर पदग्रहणं नावश्यकम् इति शंका। अधुना समाधानं क्रियते। प्राक् प्रत्यक् च दिग्वाचकौ स्तः, अतः दिग्योगे पंचमी विधानं संभवति, परन्तु षष्ठ्य तसर्थ प्रत्ययेन इति सूत्रेण पंचमीं बाधित्वा षष्ठी प्राप्नोति। यतोहि प्राक् प्रत्यक् इत्यत्र अस्ताति प्रत्यये अंचेः लुक् इति सूत्रेण अस्ताति प्रत्ययस्य लुकि प्राक् प्रत्यक् इति पदद्वयं निष्पन्नम्। एवं च अस्ताति प्रत्ययान्तः प्राक् प्रत्यक् च दक्षिणोत्तरभ्याम् अतः शुच् इत्यस्य यः अर्थः दिग्देशे कालरूपः, सो अर्थः यस्य प्रत्ययस्य सः अतसर्थ प्रत्ययः। अस्ताति प्रत्ययात् आरभ्य आहि प्रत्ययान्तं यावत् तदन्तस्य योगे षष्ठी भवति। अतः प्राक् प्रत्यक् ग्रामात् इत्यत्र षष्ठी अतसर्थ प्रत्ययेन इति सूत्रेण प्राप्तां षष्ठीं बाधनाय सूत्रे अंचूतर पदग्रहणम् आवश्यकम् इति लिखितेन समाहितम्। आच् प्रत्ययान्तस्य उदाहरणं विविच्यते अधुना। उदाहरणं भवति दक्षिणाग्रामात् इति। दक्षिणस्यां दिशि इत्यर्थे दक्षिणाताच् इति आच् प्रत्ययः, अतः आच् प्रत्ययान्तस्य दक्षिणा शब्दस्य योगे ग्राम शब्दात् पंचमी विधीयते। आहि प्रत्ययान्तस्य उदाहरणं भवति दक्षिणाहि ग्रामात् इति। अत्र दक्षिणा शब्दात् आहि च दूरे इति सूत्रेण आहि प्रत्यये दक्षिणाहि शब्दः निष्पन्नः। अतः आहि प्रत्ययान्तस्य दक्षिणाहि शब्दस्य योगे ग्रामात् इत्यत्र पंचमी विधीयते। षष्ठी अतसर्थ इति सूत्रस्य अपवादभूतम् इदं सूत्रम्। भवात् प्रभृति आरभ्य वा सेव्यो हरि इत्यत्र कथं पंचमी इति शंका आगच्छति। प्रभृति शब्द योगे पंचमी विभक्ति विधानाय किमपि सूत्रं पाणिनिना नोपदिष्टम्। अतः प्रभृति शब्दस्य योगे भवात् इत्यत्र कथं पंचमी इति शंका आगच्छति। अत्र समाधानं क्रियते। कार्तिक्याः प्रभृति इति प्रयोग विहितः भाष्यकृतः। अत्र प्रभृति शब्द योगे पंचमी साधिता भाष्ये। अतः भाष्य प्रयोगात्
प्रभृति पद योगेपि पंचमी भवति इति ज्ञाप्यते। प्रभृत्यर्थ योगेपि पंचमी। नागेशस्य मते प्रवृत्त्यर्थ योगेपि पंचमी भवति, न केवलं प्रवृत्ति शब्दस्य योगे अपितु तदर्थक शब्दस्य योगे अपि पंचमी भवति। अपादाने पंचमी इति सूत्रे यतश्च अध्वकाल निर्माणं ततः पंचमी इति वार्तिकस्य प्रत्याख्यानावसरे प्रभृति शब्दस्य अभावेपि तदर्थ सत्ता मात्रेण इत्यर्थेकेन प्रवृत्त्यर्थ योगे पंचमीति वचनेन प्रवृत्त्यर्थ योगेपि पंचमी स्यात् इति ध्वन्यते। यथा आवीचीमारभ्य मेरुपृष्ठपर्यन्तं भूलोके मेरुपृष्ठादारभ्य ध्रुवपर्यन्तं ग्रह नक्षत्र तारागण चित्रित अंतरिक्ष लोक इति भाष्य प्रयोगे आरभ्य शब्दस्य योगे मेरुपृष्ठात् इत्यत्र पंचमी विहितः। अत्र आरभ्य शब्दः प्रवृत्त्यर्थकः भवति। अतएव आरभ्य शब्दस्य योगे अपि पंचमी भवति। आवीचीमारभ्य इत्यत्र कथं पंचमी न विहिता इति पुनरपि शंका गच्छति। यदि आरभ्य शब्दस्य योगे मेरुपृष्ठात् इत्यत्र पंचमी विहिता तथैव आवीचीमारभ्य पंचमी कथं न कृता इति शंका। नेक्स्ट, अधुना समाधानम् उपस्थाप्यते। आरभ्य पदस्य अवधिः इत्यर्थः। अवधौ पंचम्यंत पदार्थस्य अभेद संबंधेन अन्वय भवति। यद्यपि आरभ्य पदस्य अवध्यर्थः किंतु विभाग भावात् ध्रुवमपाये अपादानम् इति सूत्रेण पंचमी न भवति। यद्यपि मेरुपृष्ठस्य अवधौ विशेषण विधया अन्वयो भवति तथापि प्रवृत्त्यर्थ योगे पंचमी इति भाष्यवचनात् मेरुपृष्ठ शब्दात् पंचमी विहिता। आवीचीमारभ्य इत्यत्र गृहीत्वा पदम् अध्याहृत्य आवीचीं गृहीत्वा आरभ्य इति गृहीत्वा योगे आवीची शब्दे द्वितीया विधेया इति समाहितम्। कार्तिक्याः प्रभृति ज्ञापकाश्रयणं न कर्तव्यम् इत्यस्मिन् विषये चर्चा क्रियते। वस्तुतः पूर्वोक्त ज्ञापकस्य उपयोगो नास्ति। ज्ञापक वचनं विनापि इष्टसिद्धिर्भवति। अवधित्वं तस्य समविव्याहृत पदार्थ निरूपितं गम्यमान क्रियापेक्ष्यम् इति अपादानत्वात् एव अत्र पंचमी सिद्धा। कार्तिकतो विभक्तेः। अतएव कार्तिक्य अवयवाधिक्ये आग्रहायणी घटिते मासे कार्तिकेम् आदाय गते आग्रहायणी इति बोधः। भवात् प्रभृति आरभ्य वा इत्यत्र भवकालात् विभक्तेः। अतः अत्र मरणान्ते काले भवकालम् आदाय हरिः सेव्यः इति बोधः। बहिर्योगे पंचमी भवति। उदाहरणं यथा ग्रामात् बहिः। बहिः शब्द योगे पंचमी विधानाय किमपि सूत्रं वार्तिकं वा न वर्तते। अतः ग्रामात् बहिः इत्यत्र बहिः शब्द योगे कथं पंचमी भवति इति प्रश्नः समुदेति। अपपरि बहिरंचव्यः पंचम्या इति सूत्रेण पंचम्यन्तेन सुबन्तेन सुबन्तः बहिः शब्दस्य समासो विधीयते। यदि बहिः शब्द योगे पंचमी न भवति तर्हि पंचम्यन्तेन साकं समास विधानम् असंभवं स्यात्। अतः समास विधानं व्यर्थीभूय बहिः शब्द योगे पंचमी भवति इति
ज्ञापयति। अत्र नागेशमतं विवेच्यते। अपपरिवर्जनार्थौ कर्म प्रवचनयु एव। कर्म प्रवचनीय योगे पंचमी अपांग परिवेति सूत्रेण पंचमी भवति। अतः लक्षण प्रतिपदोक्त परिभाषया अपपरिनिमित्तस्य ग्रहणं भवति। तथा च वै शब्दस्य पंचम्यन्तेन समासः सिद्धः, षष्ट्यन्तेन साकं समासस्य प्राप्तिरेव नास्ति। अतः षष्ट्यन्तेन साकं समासवारणाय वैशब्दस्य पंचम्यन्तेन साकं समास भवति इति ज्ञापनं नावश्यकम्। एवं च अपपरि अंचुतर पदानां पंचम्यन्तेन सह समासो भवति, न तु षष्ट्यन्तेन इति ज्ञापक स्वीकारोऽपि व्यर्थः। लक्षण प्रतिपदोक्त परिभाषया षष्ट्यन्तस्य समास निवृत्तिः सिद्धा एव। सूत्रे बहिशब्दस्य उपादानं कथं न कृतम् इति शंका उदेति। ज्ञापनं स्वीकृत्य बहिशब्द योगे पंचमी विधानं न करणीयम्। अन्यारार्थ इति सूत्रे एव बहिशब्दस्य उपदेशः कर्तव्यः, बहिशब्दस्य सन्निवेशः करणीयः सूत्रे, तेन पंचमी सिद्ध्यति। अतः ज्ञापक स्वीकारः न समीचीनः इति शंका आगच्छति। अत्र समाधानं क्रियते। वस्तुतः सूत्रे बहिशब्दस्य उपदेशे कृते करस्य करवो वहि इति वाक्यस्य उपपत्तिः न स्यात्, बहिशब्दस्य योगे पंचमी स्यात्। परन्तु ज्ञापकम् आश्रित्य पंचमी विधाने ज्ञापक सिद्धं न सर्वत्र इति परिभाषया करस्य करवो वहि इत्यत्र पंचमी वारणं संभवति। एवं च बहिशब्द योगे करस्य इत्यत्र षष्ठी विभक्तेः उपपत्तिः स्यात् एव। इत्थं सूत्रं व्याख्यातम्। अधुना पाठ्यस्य सारांशः उपस्थाप्यते। अन्यारात् इति विधिसूत्रम्। अनेन सूत्रेण पंचमी विभक्ति भवति। अन्य आरात् इतर ऋते दिक्शब्दः अंचुतर पद आच प्रत्ययान्त आहि प्रत्ययान्त शब्दानां योगे पंचमी भवति। सूत्रे अन्य शब्द उपादानेन अन्यार्थस्य ग्रहणं भवति। अर्थात अन्य भिन्न इतरादीनां योगे पंचमी भवति। अन्यार्थस्य ग्रहणे इतर पदस्य अंतर्भावात् सूत्रे पुनः इतर ग्रहणं प्रपंचार्थम इति लिखितेन उक्तम्। नागेशमने मते अन्य शब्देन अन्यार्थ ग्रहणं न कर्तव्यम्। नागेशमते अन्य शब्दस्य न भेद विशिष्टः अर्थः अपितु भेदः एव अर्थः। घटाद् भिन्नः इत्यत्र अनेन सूत्रेण पंचमी इति लिखितस्य मतम्। घटाद् भिन्नः इत्यत्र ध्रुवमपाय अपादानम् इति सूत्रेण अपादान संज्ञा विधीयते। एवं च अपादाने पंचमी इति पंचमी। घटात् एकः इति प्रयोगः असाधुः एव। दिशि दृष्टः शब्दः दिक्शब्दः अवयववाचक पूर्व शब्दस्य योगे पंचमी न भवति। षष्ठी अतसर्थ प्रत्ययेन इति सूत्रेण प्राप्तां षष्ठीं वारणाय सूत्रे अंचुतर पद ग्रहणं कृतम्। प्रभृति शब्द योगेपि पंचमी भवति। दीक्षितमते प्रभृत्यर्थ शब्द योगेपि पंचमी, बहिशब्द योगेपि पंचमी भवति इति शब्द।